स्वधा स्तोत्रम् ब्रह्मोवाच स्वदोच्चारमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत् स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभेत् श्राद्धशतानां च पुण्यमेव न संशयः स्वदा स्वदा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विदितां सलवेत् साध्वीं पुत्रं गुणान्वितं पितॄणां प्राणतुल्या द्विजजीवनरूपिणी श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा बहिर्गच्छ मन्मनसा पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे नित्यात्वं नित्यस्वरूपासि गुणरूपासि सुव्रते आविर्भावस्थिरोभाव सृष्टौ च प्रलये तव ॐ स्वस्तिश्च नमः स्वाहा स्वदा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां पुरासिस्त्वं स्वदा गोपी गोलोके राधिका सखी धृतोरसि स्वदात्मानं कृतं तेन स्वदा स्मृता इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि तस्थौ च सहसा सद्य स्वदा साविर्बभूवः तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्रापयुस्ते च पितरश्च प्रहर्षिताः स्वदा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत् इति श्रीब्रह्मवैवर्तमहापुराणे प्रकृतिखण्डे ब्रह्माकृतं स्वदा स्तोत्रं सम्पूर्णम्।